सर्वेभ्यो नमो नमः। अहमस्मि हितांशार्यः। अद्य मम विषयः वर्तते विश्वशान्तेराधारः संस्कृतम्। पूर्वं तु विश्वशान्तेरावश्यकता जगदीदम् आदि व्याधि पीडितं दुख दवाग्निदग्धम् अभावग्रस्तं चिंता सहस्र निश्चितम् अविश्वास पिशाच क्षुब्धम् नृशंस कर्म संत्रस्तम् अन्नाद्यभाव विशीर्ण चित्तम् क्षुत् पिपासादिविषं संदष्टं च संलक्ष्यते। देशे विदेशे सर्वस्मिंश्च भूमंडले क्रांतिर्विद्रोहस्य नरसंहारस्य च कारुणिकं दृश्यं दृश्यते। शान्तिर्नावापि न श्रुति पथमुपयाति सर्वोपि लोकस्त्रासादीनां संहाराय भयानां विध्वंसाय अविश्वासस्य चापगमाय जीवने सुख शान्तिर्मूलं किमपि तत्त्वं काम्यते। परं तत्त्वं शान्तिश्च कथमिव लभ्य विश्वशान्तिमन्तरेण कृतेपि प्रयत्ने शान्तिः सौख्यं समृद्धिश्च दुर्वापन्येव। यत्र शान्तिर्निवासस्तत्रैव सुखं वैभवं शिक्षा उन्नतिः कला विकास धर्मचर्चा संस्कृति समुदय सभ्यतोत्कर्ष कौशल विकास सौकर्यं च। विश्व शांति कथम संभवति? विश्व शांति सद्भावार्थम लोकेषु समाजेषु राष्ट्रेषु च सद्भावोदेश संवेदनायाः सहानुभूतिश्च परमावश्यकता। सद्भावादृते न परार्थ चिंतनम पर दुःखानुभूति पर शोषण वृत्तिश्च तथैव पारस्परिक विश्वासस्य च अनिवार्यत्वम्। पारस्परिक विश्वास एव सद्भावनानां प्रेरयते परार्थ साधनाय उद्बोधयते पर दुःखापहार्य और त्यज्यते स्वार्थ परित्याग पूर्वकं परातिवारणाय च मानसमुद्वेल्यते। संकीर्णा राष्ट्रीयतापि विश्व शांति प्रत्यवाय रूपेण प्रत्यप्रतिष्ठते। तुच्छ राष्ट्रीय भावनेव प्रेरिता देशा हीन बलान् विपर राष्ट्रान्यात्मसात् कर्तुं प्रयतन्ते। साम्प्रतिक्यामिस्थितो न कश्चन हीनतमोपि दुर्भिक्षादिग्रस्तोपि देशः परतंत्रता पाशं गले पादयोर्वा बन्धुं काम्यते। स्वल्प बलाः स्वल्पश्चापि देशः पराधीनता पाशं समूलमुन्मूल्य स्वातंत्र्य सुधां लेभिरे। मान्यवर महोदय केचन वादापि विश्व शांति दूषयन्ति तत्र पूंजीवादः परशोषणैक्य वृत्ति स्वार्थ साधनैक्य प्रवृत्तिश्च अशान्तिर्मूलं स्वार्थ लिप्सा स्वार्थ परता च एवं अभावग्रस्तानां देशानां सहायव्यपदेशेन पारतन्त्रं विधीयते। एतद् दोषवारणार्थं राष्ट्राणां कृते स्वावलम्बनम् एवैकं साधनम्। विज्ञानस्य दुरुपयोगोऽपि अशान्तिर्मूलं। यदि विज्ञानेन सह अध्यात्म संबद्धं न स्यात् तर्हि विज्ञानं दोषः एव। हिंसायाः परित्यागेनैव विश्व शान्तिः संभवति। विश्व शान्तिः निर्माणे संस्कृत साहित्यस्य आवश्यकता। मान्यवर महोदय यथा मृत्तिकां विना घटः तन्तुं विना पटः चन्द्रं विना यामिनी मेघं विना सौदामिनी रसं विना कविकरः न शोभते तथैव विश्व संस्कृति मानव जीवनं संस्कृतं विना न शोभते। वैदिक संस्कृत साहित्यम लौकिक संस्कृत साहित्यम भागद्वयस्य ज्ञानम् आवश्यकम्। वैदिक संस्कृतस्य स्वरूपं वेदेषु तस्मिन् काले रचितेषु अन्येषु ग्रन्थेषु चोपलभ्यते। लौकिक संस्कृतं प्राय पाणिनीय व्याकरण नियमानुसारं भवति। लौकिक संस्कृते काव्यानि पुराणानि धर्मशास्त्रं नीतिग्रन्था अलङ्कारग्रन्थ इत्यादि अनेके विषयाः उपलभ्यन्ते। संपूर्ण विश्वे धर्मस्य संरक्षणेन प्रोत्साहनेन संस्कृतं देवभाषा पदमलभत्। विश्व शांति निर्माणाय संस्कृत साहित्यस्य ज्ञानम् आवश्यकम्। संस्कृतं सर्वासां भाषाणां जननीति राष्ट्रीय अथवा अन्ताराष्ट्रीय भाषायाः संरक्षणार्थं वृद्ध्यर्थं संस्कृत भाषा ज्ञानम् आवश्यकम्। 80-90% पदानि संस्कृत भाषा संबद्धानि एव। अतः राष्ट्रीय प्रादेशिक आर्य भाषा संस्कृत भाषा एव समुत्पन्ना इति निश्चयेन वक्तुं शक्यते। अतः संस्कृत भाषायां सार्वभौमिकता वर्तते। मानव परिवारवत भाषा परिवारेपि परिवारांतर्गत भाषानां शब्दावली पदरचना संबंधी समादृश्यं दृश्यते। एतानि सर्वाणि संस्कृत साहित्यम् अवलम्ब्य एव सम्यक् प्रकारेण ज्ञातुं शक्यते। समृद्ध विश्व शांति निर्माणार्थं मानवानां बौद्धिक विकास आध्यात्मिक नैतिक ज्ञानञ्च संस्कृत भाषया एव संभवति। उत्तम चरित्रस्य महत्वपूर्णं स्थानं विद्यते। चरित्रहीनता मानव जीवनं क्लिष्टतायां पातयति। चरित्रवान् व्यक्ति समाज सेवकः आचरणवान् आदरणीयः पूजनीयः च भवति। एतदर्थम् उत्तम चरित्रस्य निर्माणं परम आवश्यकम्। चरित्र निर्माणे तु संस्कृत भाषायां महत्वपूर्णं स्थानं विद्यते। यथा कथित मातृवत् परदारेषु परद्रव्येषु लोष्टवत् आत्मवत् सर्वभूतेषु यः पश्यति सः पंडितः। विश्व शांति निर्माणे बंधुत्व भावना अस्मिन् युगे विश्वस्य एकता महत्वपूर्णं वर्तते। संस्कृत भाषायां वसुधैव कुटुंब भावना संबद्धाः श्लोकाः बहवः सन्ति। प्राचीन कालात् आरभ्य आधुनिक संस्कृत काल पर्यन्तं सर्वत्र एतादृशा कौटुम्बिकी भावना विलस्यन्त्येव।
मान्यवर महोदय, संस्कृत भाषां विना संपूर्ण विश्व इतर भाषासु कुत्रापि दृश्य लोकोत्तर भावना न परिदृश्यते। उदारचेताः विश्वमेव कुटुम्बमेव भावयन्ति। विद्यमानाः सर्वे सुखिनः स्युः, सर्वे निरोगिणः भवन्तु, ब्रह्माण्डे सर्वे सुखिनः सन्तु, सर्वमंगल कामनया देवी स्तुति त्रैलोक्य स्वदेशस्य कामना संस्कृत भाषायां प्राप्यते। यथा कथितात् अयम निजः परो वेति गणना लघु चेतसाम उदारचरितानां तु वसुधैव कुटुम्बकम इत्युक्त्वा अहं विरमामि। ओम शम।